सुब्रह्मण्यत्रिशतिस्तोत्रम् श्रीं सौं शरवणभवश्चरश्चन्द्रायुतप्रभः शशाङ्कशेखरसुतः शचीमाङ्गल्यरक्षकः शतायुष्यप्रदाता च शतकोटिरविप्रभः शचीवल्लभसुप्रीतः शचीनायकपूजितः शचीनाथ चतुर्वक्त्रदेवदैत्याभिवन्दितः शचीशार्तिहरश्चैव शम्भुः शम्भूपदेशकः शङ्करः शङ्करः प्रीतः शम्याककुसुमप्रियः शङ्कुकर्णमहाकर्ण प्रमुखाद्यभिवन्दितः शचीनाथः सुता प्राणनायकः शक्तिपाणिमान् शङ्खपाणिः प्रियः शङ्कोपमषड्घलसुप्रभः शङ्खघोषः प्रियः शङ्खचक्रशूलाधिकायुधः शङ्खधाराभिषेकादि प्रियशङ्करवल्लभः शब्दब्रह्ममयश्चैव शब्दमूलान्तरात्मकः शब्दप्रियः शब्दरूपः शब्दानन्दः शचीस्तुतः शतकोटिप्रविस्तारयोजनायतमन्दिरः शतकोटिरविप्रख्यरत्नसिंहासनान्वितः शतकोटिमगर्षीन्द्रसेवितो भयपार्श्वभूः शतकोटिः सुरस्त्रीणां नृत्तसङ्गीतकौतुकः शतकोटीन्द्रदिक्पाल अस्तचामरसेवितः शतकोट्यखिलाण्डादिमहाब्रह्माण्डनायकः शङ्खपाणिविधिभ्यां च पार्श्वयोरुपसेवितः शङ्खपद्मनिधीनां च कोटिभिः परिसेवितः शशाङ्कादित्यकोटिभिः सव्यदक्षिणसेवितः शङ्खपालाद्यष्टनागकोटिभिः परिसेवितः शशाङ्कारपतङ्गादिग्रहनक्षत्रसेवितः शशिभास्करभौमादिग्रहदोषार्तिभञ्जनः शतपत्रद्वयकरः शतपत्रार्चनप्रियः शतपत्रसमासीनः शतपत्रासनस्तुतः शरीरब्रह्ममूलादि षडाधारनिवासकः शतपत्रसमुत्पन्न ब्रह्मगर्वविभेदनः शशाङ्कार्धजटाजूटः शरणागतवत्सलः रकाररूपो रमणो राजीवाक्षो रहो गतः रतीशकोटिसौन्दर्यो रविकोट्युदयप्रभुः रागस्वरूपो रागग्नो रक्ताञ्जप्रिय एव च राजराजेश्वरी पुत्रो राजेन्द्रविभवप्रदः रत्नप्रभाकिरीटाग्रो रविचन्द्राग्निलोचनगा रत्नाङ्गदमगा भागो रत्नताटङ्गभूषणगा रत्नकेयूरभूषाढ्यो रत्नहारविराजितः रत्नकिङ्किणिकाश्चादि भक्तसत्कटिशोभितः रवसंयुक्तरत्नाभनूपुराङ्घ्रिसरोरुहः रत्नकङ्कणचूल्यादि सर्वाभरणभूषितः रत्नसिंहासनासीनो रत्नशोभितमन्दिरः राकेन्दुमुखषट्कश्च रमावाण्यादिपूजितः राक्षसामरगन्धर्व कोटिकोट्यभिवन्दितः रणरङ्गे मगादैत्यसङ्ग्रामजयकौतुकः राक्षसानीकसंहार कोपाविष्टायुधान्वितः राक्षसाङ्गसमुत्पन्न रक्तपाणप्रियायुधः रवयुक्तधनुरस्तो रत्नकुक्कुटधारणः रणरङ्गजयो रामास्तोत्रस्त्रवणसौतुकः रम्भाघृताचिविश्वाची मेकमाद्यभिवन्दितः रक्तपीताम्बरधरो रक्तगन्धानुलेपनः रक्तद्वादशपद्माक्षो रक्तमाल्यविभूषितः रविप्रियो रामणेशः स्तोत्रसाममनोहरः
राज्यप्रदो रन्ध्रगुह्यो रतिवल्लभसुप्रियः रणानुबन्धनिर्मुक्तो राक्षसानीकशासकः राजीवसम्भवद्वेषी राजीवासनपूजितः रमणीयमगाचित्रमयूरारूढसुन्दरगा रमानाथस्तुतो रामो रकाराकर्षणक्रियगा वकाररूपो वरदो भद्रशक्त्यभयान्वितगा वामदेवादिसम्पूज्यो वज्रपाणिमनोहरः वाणीस्तुतो वासवेशो वल्लीकल्याणसुन्दरगा वल्लीवदनपद्मार्को वल्लीनेत्रोत्पलोडुपः वल्लीद्विनयनानन्दो वल्लीचित्ततटामृतम् वल्लीकल्पलतावृक्षो वल्लीप्रियमनोहरः वल्लीकुमुदहास्येन्दुगो वल्लीभाषितसुप्रियगा वल्लीमनोहृसौन्दर्यो वल्लीविद्युत्लताघनगा वल्लीमङ्गलवेषाढ्यो वल्लीमुखवशङ्करगा वल्लीकुचगिरिद्वन्द्वकुङ्कुमाङ्गितवक्षकः वल्लीशो वल्लभो वायुसारथिर्वरुणस्तुतगा वक्रतुण्डानुजो वत्सो वत्सलो वत्सरक्षकः वत्सप्रियो वत्सनाथो वत्सवीरगणावृतगा वारणाननदैत्यग्नो वातापिग्नोपदेशकः वर्णगात्रमयूरस्थो वर्णरूपो वरप्रभुः वर्णस्थो वारणारूढो वज्रशक्त्यायुधप्रियगा वामाङ्गो वामनयनो वचद्भ्रुवामनप्रियगा वरवेशधरो वामो वाचस्पतिसमर्चितगा वसिष्ठादिमुनिश्रेष्ठवन्दितो वन्दनप्रियगा वकारनृपदेवः श्रीचोरभूतारिमोगणगा नकाररूपो नादान्तो नारदादिमुनिस्तुतगा नकारपीठमध्यस्थो नगभेदी नगेश्वरगा नकारनादसन्तुष्टो नागासनरतस्थितगा नकारजपसुप्रीतो नानावेशो नघप्रियगा नकारबिन्दुनिलयो नवग्रहस्वरूपकः नकारपटनानन्दो नन्दिकेश्वरवन्दितगा नकारघण्टानिनदो नारायणमनोहरः नकारनादश्रवणो नलिनोद्भवशिक्षकः नकारपङ्कजादित्यो नववीराधिनायकः नकारपुष्पभ्रमरो नवरत्नविभूषितगा नकारानर्घशयनो नवशक्तिसमावृतगा नकारवृक्षकुसुमो नाट्यसङ्गीतसुप्रियगा नकारबिन्दुनादज्ञो नयज्ञो नयनोद्भवः नकारपर्वतेन्दाग्रसमुत्पन्नसुधारणीये नकारपेटकमणिये नागपर्वतमन्दिरगा नकारकरुणानन्दो नादात्मा नागभूषणगा नकारकिङ्किणीभूषो नयनादृश्यदर्शनगा नकारवृषभावासो नामपारायणप्रियगा नकारकमलारूढो नामानन्तसमन्वितगा नकारतुरगारूढो नवरत्नादिदायकः नकारमकुटज्वालामणिर्नवनिधिप्रियगा नकारमूलमन्त्रार्थो नवसिद्धादिपूजितः नकारमूलनादान्तो नकारस्तम्भनक्रियः भकाररूपो भक्तार्थो भवो भर्गो भयापहः भक्तप्रियो भक्तवन्द्यो भगवान् भक्तवत्सलः भक्तार्तिभञ्जनो भद्रो भक्तसौभाग्यदायकः भक्तमङ्गलदाता च भक्तकल्याणदर्शनः भक्तदर्शनसन्तुष्टो भक्तसङ्गसुपूजितः भक्तस्तोत्रप्रियानन्दो भक्ताभीष्टप्रदायकः भक्तसम्पूर्णफलदो भक्तसाम्राज्यभोगदः
भक्तसालोक्य सामीप्य रूपमोक्षवरप्रदः भवौषधि भवग्नश्च भवारण्यदबानलः भवान्धकारमार्ताण्ड भववैद्यो भयायुधम् भवशैलमगावज्रो भवसागरनाविकः भवमृत्युभयध्वंसी भावनातीतविग्रहः भवभूतपिशाचघ्नो भास्वरो भारतीप्रियगा भाषितध्वनिमूलान्तो भावाभावविवर्जितः भानुकोपपितृध्वंसी भारतीशोपदेशकः भार्गवीनायकः श्रीमद्भागिनेयो भवोद्भवः भारक्रौञ्चासुरद्वेषो भार्गवीनाथवल्लभः भटवीरनमस्कृत्य भटवीरसमावृतः भटतारागणोद्वीषो भटवीरगणस्तुतः भागीरथेयो भाषार्थ भावनाशबरिप्रियः भकारी कलिचोरारि भूतात्युच्चाटनोद्यतः वकारसुकला संस्थो वरिष्ठो वसुधायकः वकारकुमुदेन्दुश्च वकाराब्धिसुधामयका वकारामृतमाधुर्यो वकारामृतदायकः दक्षे वज्राभीतियुतो वामे शक्तिवरान्वितः वकारो दधि पूर्णेन्दुः वकारो दधि मौक्तिकम् वकारमेकसलिलो वासवात्मजरक्षकः वकारफलसारज्ञो वकारकलशामृतम् वकारपङ्कजरसो वसुर्वंशविवर्धनः वकारदिव्यकमलभ्रमरो वायुवन्दितः वकारशशिशङ्काशो वज्रपाणिसुताप्रियः वकारपुष्पसद्गन्धो वकारतटपङ्कजम् वकारभ्रमरध्वान्तो वयस्तेजो बलप्रदः वकारवनितानाथो वश्याद्यष्टप्रियाप्रदः वकारफलसत्कारो वकाराज्यसुतासनः वर्चस्वी वाङ्मनोतीतो वाताप्यरिकृतप्रियः वकारवटमूलस्थो वकारजलधिस्तटः वकारगङ्गावीगाब्धिः वज्रमाणिक्यभूषणः वातरोगहरो वाणिगीतश्रवणकौतुकः वकारमकारारूढो वकारजलधिपतिः वकारामलमन्त्रार्थो वकारगृगमङ्गलम् वकारस्वर्गमागेन्द्रो वकारारण्यवारणः वकारपञ्जरशुको वलारितनयस्तुतः वकारमन्त्रमलयः सानुमन्मदमारुतः वाद्यन्तभान्तषट्क्रम्य जपान्ते शत्रुभञ्जनः वज्र अस्तसुतावल्ली वामदक्षिणसेवितः वकुलोत्पलकादम्ब पुष्पधामस्वलङ्कृतः वज्रशक्त्यादिसम्पन्न द्विषत्पाणिसरोरुहः वासनागन्धलिप्ताङ्गो वषट्कारो वशीकरः वासनायुक्तताम्बूलपूरिताननसुन्दरः वल्लभानाथसुप्रीतो वरपूर्णामृतो दधिः इति श्रीसुब्रह्मण्यत्रिशतिस्तोत्रम् सम्पूर्णम्।